बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते एकादश स्कंधे अथ एकविंशो अध्यायः। श्री भगवान उवाच य एतान्मत्पथो हित्वा भक्तिज्ञान क्रियात्मकान् क्षुद्रान् कामांश्चलैः प्राणैर्दुषन्तः संसरन्ति ते स्वे स्वेधिकारे या निष्ठा सगुणः परकीर्तितः विपर्ययस्तु दोषः स्यात् उभयोरेष निश्चयः शुद्धि विधीयेते समानेष्वपि वस्तुषु द्रव्यस्य विचिकित्सार्थं गुणदोषौ शुभाशुभौ धर्मार्थं व्यवहारार्थं यात्रार्थमिति चानघ दर्शितोऽयं मयाचारो धर्ममुद्वहतां धुरं भूम्यं वग्यनीलाकाशा भूतानां पञ्चधातवः आब्रह्मस्थावरादीनां शारीरा आत्मसंयुताः वेदेन नाम रूपाणि विषमाणि शमेष्वपि धातुषुद्धव कल्प्यन्ते एतेषां स्वार्थसिद्धये देशकालादिभावानां वस्तूनां मम सत्तम गुणदोषौ विधीयेते नियमार्थं हि कर्मणाम् अकृष्णसारो देशानां ब्रह्मण्यो शुचिर्भवेत् कृष्णसारोऽपि सौवीर कीकटा संस्कृतेरिणं कर्मण्यो गुणवान् कालो द्रव्यतः स्वत एव वा यतो निवर्तते कर्म सदोषो कर्म कः स्मृतः द्रव्यस्य शुद्धय शुद्धि च द्रव्येण वचनेन च संस्कारेणाथ कालेन महत्त्वाल्पतयाथवा शक्त्या शक्तयाथवा बुद्ध्या समृद्धया च यदात्मने अघं कुर्वन्ति हि यथा देशावस्थानुसारतः धान्यदार्वस्थितन्तूनां रसतैजसचर्मणां कालव्यायव्यग्निमृत्तो यैः पार्थिवानां युतायुतैः अमेध्यलिप्तं यद् येन गन्धं लेपं व्यपोहति भजते प्रकृतिं यस्य भजते प्रकृतिं तस्य तच्छौचं तावदिष्यते स्नानदान तपोवस्था वीर्य संस्कार कर्मभिः मतस्मृत्या चात्मनः शौचं शुद्धः कर्माचरेद्विजः मंत्रस्य चापरे ज्ञानं कर्मशुद्धिर्मदर्पणम् मंत्रस्य चापरे ज्ञानं कर्मशुद्धिर्मदर्पणं धर्मः सम्पद्यते षड्भिरधर्मस्तु विपर्ययः क्वचिद् गुणोऽपि दोषः स्यात् दोषोऽपि विधिना गुणः गुणदोषार्थनियमस्तद्भिदामेव बाधते समानकर्माचरणं पतितानां न पातकम् औत्पत्तिको गुणः संगो न शयानः पतत्यधः यतो यतो निवर्तेत विमुच्येत ततस्ततः एष धर्मो नृणां क्षेमः शोकमोहभयापहः विषयेषु गुणाध्यासात् पुंसः संगस्ततो भवेत् संगान् तत्र भवेत् कामः कामादेव कलिर्नृणां कले दुर्विषः क्रोधस्तमस्तमनुवर्तते तमसा ग्रस्यते पुंसस्तमोगुणोऽभिजायते
चेतना व्यापिनी द्रुतं तया विरहितः साधो जन्तुः शून्याय कल्पते ततोऽस्य स्वार्थविभ्रंशो मूर्छितस्य मृतस्य च विषयाभिनिवेशेन नात्मानं वेद न परं वृक्षजीविकया जीवन व्यर्थं वस्त्रेव यः श्वसन् फलश्रुतिरियं नृणां न श्रेयो रोचनं परं श्रेयो विवक्षया प्रोक्तं यथा वैसज्यरोचनम् उत्पत्त्यैव हि कामेषु प्राणेषु स्वजनेषु च आसक्तमनसो मर्त्या आत्मनोऽनर्थहेतुषु न तान् विदुषः स्वार्थं भ्राम्यतो व्रजिनाध्वनि कथं युञ्ज्यात् पुनस्तेषु तास्तमो विशतो बुधः एवं व्यवसितं केचिद् अविज्ञाय कुबुद्धयः फलश्रुतिं कुसुमितां न वेदज्ञा वदन्ति कामिनः कृपणा लुब्धाः पुष्पेषु फलबुद्धयः अग्निमुग्धा धूमतान्ताः स्वं लोकं न विदन्ति ते नाते मामङ्ग जानन्ति हृदयस्थं य इदं यतः उक्तसष्ट्राह्य सूत्रपो यथा निहारचक्षुषः ते मे मतं विज्ञाय परोक्षं विषयात्मकाः हिंसायां यदि रागः स्याद् यज्ञ एव न चोदना हिंसा विहाराह्या लब्धैः पशुभिः स्वसुखेच्छया यजन्ते देवता यज्ञैः पितृभूतपतीन् खलाः स्वप्नोपममुं लोकं संतं श्रवणप्रियम् असंतं श्रवणप्रियम् आशिषो हृदि संकल्प्य त्यजन्त्यर्थान् यथा वणिक् रजः सत्त्वतमो निष्ठा रजः सत्त्वतमोजुषः उपासत इन्द्रमुख्यान् देवादीन् तथैव माम् इष्टवेः देवता यज्ञैर्गत्वा रंस्यामहे दिवि तस्यान्त इह भूयास्म महाशाला महाकुलाः एवं पुष्पितया वाचा व्याक्षिप्तमनसां नृणां मानिनां चातिस्तब्धानां मदवार्तापि न रोचते वेदा ब्रह्मात्मविषया स्त्रीकाण्डविषया इमे परोक्षवादा ऋषयः परोक्षं मम चाप्रियं शब्दब्रह्मसदुर्बोधं प्राणेन्द्रियमनोमयम् अनन्तपारं गम्भीरं दुर्विगाह्यं समुद्रवत् मयोपबृंहितं भूम्ना ब्रह्मणानन्तशक्तिना भूतेषु घोषरूपेण विशेषोणेव लक्ष्यते यथोर्णनाभिर्हृदयात् ऊर्णामुद्गमते मुखात् आकाशात् घोषवान् प्राणो मनसा स्पर्शरूपिणा छन्दोमयोऽमृतमयः सहस्रपदवीं प्रभुः ओंकाराद् व्यञ्जितस्पर्शस्वरोष्मान्तः स्थभूषितां विचित्रभाषा विततां छन्दोभिश्चतुरुत्तरैः अनन्तपारं बृहतीं सज्जत्याक्षिपते स्वयं गायत्र्युष्णि अनुष्टुप् च बृहती पङ्क्तिरेव च त्रिष्टुब्जगत्यतिच्छन्दो हृत्या ह्यत्यत्यष्टयति जगद्विराट् किं विधत्ते किमाचष्टे किमनूद्य विकल्पयेत् इत्यस्या हृदयं लोके नान्यो मद्वेद कश्चन मां विधत्ते मां विकल्प्यापोह्यते त्वहम् एतावान् सर्ववेदार्थः शब्द आस्थाय मां वेदां माया मात्रं नूद्यान्ते प्रतिषिद्धे प्रसीदति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
एकादश स्कंधे एकविंशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ द्वाविंशो अध्यायः। श्री उद्धव उवाच कथितत्वानि विश्वेश संख्यातान् ऋषिभिः प्रभो नवैकादश पञ्चत्रीन् यात्तत्वमिह शुश्रुम केचिद् षड्विंशति प्राहुर्परे पञ्चविंशतितम केचिद् षड्विंशति प्राहुर् अपरे पञ्चविंशतिं सप्तैके नवषट्के चत्वार्येकादशा परे केचित् सप्तदश प्राहुः षोडशैके त्रयोदशः एतावत्त्वं हि संख्यानां ऋषयो यद्विवक्षया गायन्ति पृथगायुष्मन् निदं नो वक्तुमर्हसि। श्री भगवान उवाच युक्तं च सन्ति सर्वत्र भाषन्ते ब्राह्मणा यथा मायं मदीयाम् उद्गृह्य वदतां किं नु दुर्घटं नैतदेवं यथार्थ त्वं यदहं वच्मि तत्तथा एवं विवदतां हेतुं शक्तयो मे दुरत्ययाः यासां व्यतिकरादासीद् विकल्पो वदतां पदं प्राप्तेशं दमेप्येति बाधस्तम अनुशाम्यति परस्परानुप्रवेशात् तत्त्वानां पुरुषर्षभ पौर्वापर्यप्रसंख्यानं यथा वक्तुर्विवक्षितम् एकस्मिन्नपि दृश्यन्ते प्रविष्टानि तराणि च पूर्वस्मिन् वा परस्मिन् वा तत्त्वे तत्त्वानि सर्वशः पौर्वापर्ये मतोमीसां प्रसंख्यानम् अभीप्सतां यथा विविक्तं यद्वक्त्रं गृह्णीमो युक्तिसम्भवात् अनाद्यविद्यायुक्तस्य पुरुषस्यात्मवेदनं स्वतो न संभवादन्ये तत्त्वज्ञो ज्ञानदो भवेत् पुरुषेश्वरयोरत्र न वैलक्षण्यमन्वपि तदन्यकल्पना पार्था ज्ञानं च प्रकृतिर्गुणः प्रकृतिर्गुणसाम्यं वै प्रकृतेरनात्मनो गुणाः सत्त्वं रजस्तम इति स्थित्युत्पद्यन्ते हेतवः सत्त्वं ज्ञानं रजः कर्म तमो ज्ञानमिहोच्यते गुणव्यतिकरः कालः स्वभावः सूत्रमेव च पुरुषः प्रकृतिर्व्यक्तम् अहंकारो नभो नीलः ज्योतिरापः क्षितिरिति तत्त्वानि युक्तानि मे नवः श्रोत्रं त्वग्दर्शनं घ्राणो जिह्वेति ज्ञानशक्तयः वाक्पाण्ड्युपस्थपायवङ्घ्रिं कर्माण्यङ्गो भयं मनः शब्दः स्पर्शो रसो गन्धो रूपं चेत्यर्थजातयः गत्युक्त्यो उत्सर्गशिल्पानि कर्मायतनसिद्धयः सर्गादौ प्रकृतिर्ह्यस्य कार्यकारणरूपिणी सत्त्वादिभिर्गुणैर्धत्ते पुरुषो व्यक्त ईक्षते व्यक्तादयो विकुर्वाणा धातवः पुरुषेच्छया लब्धवीर्याः सृजन्त्यण्डं संहताः प्रकृतिर्बलात् सप्तैव धातव इति तत्रार्थाः पञ्चखादयः ज्ञानमात्मोभयाधारस्ततो देहेन्द्रियाशवः षडित्यत्रापि भूतानि पञ्चषष्ठः परः पुमान् तैर्युक्त आत्मसम्भूतैः सृष्टवेदं समुपाविशत् चत्वार्येवेति तत्रापि तेज आपोन्नमात्मनः जातानि तैरिदं जातं जन्मावयविनः खलु
संख्यानि सप्तदशके भूतमात्रेन्द्रियाणि च पञ्चैकमनसा आत्मा सप्तदशः स्मृतः तद्वत् षोडशसंख्याने आत्मैव मन उच्यते भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश एकादशत्तु आत्मासौ महाभूतेन्द्रियाणि च अष्टौ प्रकृतयश्चैव पुरुषश्च नवेत्यथ इति नानाप्रसंख्यानं तत्त्वानां रसभिः कृतं सर्वं न्याय्यं युक्तिमत्वाद् विदुषां किं शोभनम्। श्री उद्धव उवाच प्रकृतिः पुरश्चोभौ यदप्यात्मविलक्षणौ अन्योन्यापाश्रयात् कृष्ण दृश्यते नभिदातयोः प्रकृतौ लक्ष्यते ह्यात्मा प्रकृतिश्च तथात्मनि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि छेत्तुमर्हसि सर्वज्ञ वचोभिर्नयनैपुणैः त्वत्तो ज्ञानं हि जीवानां प्रमोषस्तेऽत्र शक्तितः त्वमेव ह्यात्ममायया गतिं वेत्थ न चापरः। श्री भगवान उवाच प्रकृतिः पुरुषश्चेति विकल्पः पुरुषर्षभ एष वैकारिकः सर्गो गुणव्यतिकरात्मकः ममाङ्गमाया गुणमय्यन् एकधा विकल्पबुद्धिश्च गुणैर्विधत्ते वैकारिकस्त्रिविधोऽध्यात्ममेकम् अथाधिदैवम् अधिभूतमन्यत् दृग्रूपमार्कं वपुरत्र रन्ध्रे परस्परं सिद्ध्यति यः स्वतः खे आत्मा यदेषामपरो याद्यः स्वयानुभूत्याखिलसिद्धसिद्धिः एवं त्वगादि श्रवणादि चक्षुर्जिह्वादि नासादि च चित्तयुक्तं योऽसौ गुणक्षोभकृतो विकारः प्रधानमूलान् महता प्रसूतः अहं त्रिवन्मोह विकल्प हेतुर्वैकारिकस्तामस इन्द्रियश्च आत्मा परिज्ञानमयो विवादो यस्तीति नास्तीति विदार्थनिष्ठः व्यर्थोऽपि नैवो परमेत पुंसां मत्तः परावृत्त धियां स्वलोकात्। श्री उद्धव उवाच आत्मा परिज्ञानमयो विवादो ह्यस्तीति नास्तीति विदार्थनिष्ठः व्यर्थोऽपि नैवो परमेत पुंसां मत्तः परावृत्त धियां स्वलोकात्। श्री उद्धव उवाच त्वत्तः परावृत्त धियः स्वकृतैः कर्मभिः प्रभो उच्चावचान् यथा देहान् गृह्णन्ति विसृजन्ति च तन्ममाख्याहि गोविन्द दुर्विभाव्यमनात्मभिः न ह्येतत्प्रायशो लोके विद्वांसः सन्ति वञ्चिताः। श्री भगवान उवाच मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकान् लोकं प्रत्याप्रयात्यन्य आत्मा तदनुवर्तते ध्यायन् मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत सीदत कर्मतन्त्रं स्मृतिस्तदनुशाम्यते विषयाभिनिवेशेन नात्मानं यत् स्मरेत् पुनः जातोर्वै कस्यचिद्धेतोर्मृत्युरन्त्यन्तविस्मृतिः जन्मत्वात्मतयात् पुंसः सर्वभावेन भूरिद विषयस्वीकृतिं प्राहुर्यथा स्वप्नमनोरथः स्वप्नं मनोरथं चेत्थं प्राक्तनं न स्मरत्यसौ तत्र पूर्वमिवात्मानम् अपूर्वं चानुपश्यति इन्द्रियायन सृष्ट्येदं त्रैविध्यं
भाति वस्तुनि बहिरन्तर्भिदा हेतुर्जनो सज्जन कृद यथा नित्यदा ह्यङ्गभूतानि भवन्ति न भवन्ति च कालेनालक्ष्य वेगेन सूक्ष्मत्वान् तन्न दृश्यते यथार्चिसां श्रोतसां च फलानां वा वनस्पतेः तथैव सर्वभूतानां वयोवस्थादयः कृताः सोऽयं दीपोर्चिसां यद्वत् श्रोतसां तदिदं जलं सोऽयं पुमानिति नृणां मृषागीर्धीर्मृषायुषां मा स्वस्य कर्मबीजेन जायतोऽसोऽप्ययं पुमान् म्रियते वामरो भ्रान्त्या यथाग्निर्दारुसंयुतः निषेकगर्भजन्मानि बाल्यकौमारयौवनं वयो मध्यं जरामृत्युरित्यवस्थास्तनोर्नव एता मनोरथमयैर्यन्यस्योच्चावचस्तनुः गुणसङ्गादुपादत्ते क्वचित् कश्चिज्जहाति च आत्मनः पितृपुत्राभ्याम् अनुमेयौ भवाप्ययौ न भवाप्यवस्तूनाम् अभिज्ञो द्वैलक्षणः तरोर्बीजविपाकाभ्यां यो विद्वान् जन्म संयमौ तरोर्विलक्षणो द्रष्टा एवं द्रष्टा तनो पृथक् प्रकृतेरेवमात्मानं विविच्याबुधः पुमान् तत्त्वेन स्पर्शसम्मूढः संसारं प्रतिपद्यते सत्त्वसङ्गादृशीन् देवान् रजसासुरमानुषान् तमसा भूततिर्यक्त्वं भ्रामितो याति कर्मभिः नृत्यतो गायतः पश्यन् यथैवानुकरोति तान् एवं बुद्धिगुणान् पश्यन् ननिहोप्य अनुकार्यते यथाम्भसा प्रचलता तर्वोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते भ्रमतीव भू यथा मनोरथधियो विषयानुभवो मृषा स्वप्नद्रष्टाश्चदासार्ह तथा संसार आत्मना अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा तस्मादुद्धव मा भुङ्क्षो विषयान् सदिन्द्रियैः आत्मा ग्रहणनिर्भातं पश्य वैकल्पिकं भ्रमं क्षिप्तो वमानितो सद्भिः प्रलब्धो शूयितोऽथवा ताडितः सन्निबद्धो वा वृत्त्या वा परिहापितः निष्ठितो मूत्रितो वाग्यैर्बहुधैवं प्रकम्पितः श्रेयस्कामः कृच्छ्रगत आत्मना आत्मानमुद्धरेत्। श्री उद्धव उवाच यथैव मनुबुद्धेयं वदनो वदताम्बर शुद्धशहमिमं मन्ये आत्मन्यसदतिक्रमं विदुषामपि विश्वात्मन् प्रकृतिर्हि बलीयसी ऋते त्वद्धर्मनिरतान् शान्तास्ते चरणालयान्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादश स्कन्धे 22 बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।